पार्वत्युवाच मन्त्राणां परमं मन्त्रं गुह्यानां गुह्यमेव च ब्रूहि मे नारसिंहस्य तत्त्वं मन्त्रस्य दुर्लभम् शङ्कर उवाच वृत्तोत्पुल्लविशालाक्षं विपक्षक्षयदीक्षितं निनादत्रस्तविश्वाण्डं विष्णुं उग्रं नमाम्यहम् सर्वैरवद्यतां प्राप्तं सबलौघं दिते सुतं नकाग्रैः शकले चक्रे यस्तं वीरं नमाम्यहम् पदावष्टब्दपातालं मोद्दाविष्टत्रिविष्टपं भुजप्रविष्टाष्टदिशं महाविष्णुं नमाम्यहम् ज्योतींश्यर्घेन्दुनक्षत्र ज्वलनादेन्यनुक्रमात् ज्वलन्ति तेजसा यस्य तं ज्वलन्तं नमाम्यहम् सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा यो जानाति नमाम्याद्यं तमहं सर्वतोमुखम् नरवत्सिंहवश्चैव यस्य रूपं महात्मनः महासटं महादंष्ट्रं तं नृसिंहं नमाम्यहम् यन्नामस्मरणाद्भीताः भूतवेतालराक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहम् सर्वोऽपियं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया दुष्टः यस्तं भद्रं नमाम्यहम् साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगणान्वितं भक्तानां नाशयेद्यस्तु मृत्युमृत्युं नमाम्यहम् नमस्कारात्मकं यस्मै विदाय आत्मनिवेदनं त्यक्तदुःखोऽखिलान् कामान् अश्रन्तं तं नमाम्यहम् दासभूतास्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि ते दासः इति मत्वा नमाम्यहम् शङ्करेणादरात् प्रोक्तं पदानां तत्त्वमुत्तमम् त्रिसंज्ञं यः पठेत् तस्य श्रीविद्यायुश्च वर्धते इति श्रीशङ्करकृत श्रीनृसिंहमन्त्रराजपदस्तोत्रं सम्पूर्णम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् वज्रणकाय विद्महे तीक्ष्णदुष्टाय धीमहे तन्नो नारसिंह प्रचोदयात् अहो वीर्यं अहो शौर्यम् अहो बाहुपराक्रमः नारसिंहं परं दैवम् अहो बिलम् अहो बलम् ॐ शान्तिः शान्तिः शान्तिः।